श्रीमन्महागणाधिपते नमः। सुमकस्य गदन्तस्य कपिलो गजकर्णिकः लम्बोदरस्य विकटो विघ्ननाशगणाधिपः धूम्रगे दुर्गणाध्यक्ष बालचन्द्रगजाननः द्वादशैतानि नामानि यः पठयतृणयादवे विद्यारम्भविवाहे च प्रवेशनिर्गमे तथा सङ्ग्रामे सङ्कटस्य विघ्नस्य न जायते। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अवेशितार्थसिद्धर्थं पूजितो हस्तुरासुरे सर्वविघ्नहर तस्मै श्रीगणाधिपते नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा सर्वकारेषु नास्ति देशाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिं तदेव लग्नं सुदनं तदेवाधाराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दुवरस्य हृदयस्थो जनार्दनः। विनायकं गुरुं भानं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणमादौ सर्वकार्यार्थसिद्धे। यत्र योगीश्वरो कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीविजयर्भूतिर्ध्रुवानीतिर्भतिर्भुम सर्वे चारम्भकारे सूत्रे श्रीभुवनेश्वरः देवादिचन्द्रः सिद्धिं ब्रह्मेशान जनार्दनः। इष्टदेवताभ्यं नमः। कुलदेवताभ्यं नमः। स्थानदेवताभ्यं नमः। वास्तुदेवताभ्यं नमः। ग्रामदेवताभ्यं नमः। आदित्यादिनवग्रहदेवताभ्यं नमः। अष्टदिक्पालकदेवताभ्यं नमः। श्रीवरसिद्धिविनायकदेवताभ्यं नमः। श्रीलक्ष्मीवेङ्कटेश्वर शाकाम्बरी श्रीरेणुकायल्लम्म देवताभ्यं नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। यस्समेतु ते विश्वतः सोमरुष्टियं भववाजस्य संहते ओमाप्यायस्समेतु ते विश्वतः सोमरुष्टियं भववाजस्य संहते ओमाप्यायस्समेतु ते विश्वतः सोमरुष्टियं भववाजस्य संहते ओमाप्यायस्समेतु ते विश्वतः अधिक्राविण्णाकारिशं ज्येष्ठो रस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणा आयुग्नस्तारिषद ॐ दधिक्रा ಎಣ್ಣೆ ಗಿಂಡಿ ಎಲ್ಲಿಟ್ಟಿ ಎಣ್ಣೆ ಗಿಂಡಿ घृतं मिमीक्षे घृतमस्य योनिर्घृते श्रीतो घृतमवस्य धाम अनुस्वधमावह मादयस्व स्वाहकृतं वृषभवक्षे हव्यं मधुवातारुतायते मधुक्षरन्ते सिन्धवः मार्द्वेनवः सन्तोषदे मधुनक्तमुदोषस मधुमत्पार्थिवं व्रजः मधोदौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाग्नम् अस्तु सूर्यः माद्विर्गावो भवन्तु नः। साविददेवताभ्यं नमः। घृतमधुस्नानं समर्पय करिष्ये। ॐ स्वादुः भवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहृदो नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमामदाभ्यः स्थापितदेवताभ्यं नमः। शर्करस्नानं समर्पयामि महाफलोदकेन स्नानम्
ॐ मया फलनीराफलपुष्पायाश्च पुष्पिणिः बृहस्पते प्रसूदास्थान मुञ्चन्तं मसः सहे रत्नानि दासुषे सुवाते सवितावकः चित्रमीमहे ॐ तच्छम्योरारणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुष्येभ्यः